मेव च कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम् दैत्यानाम् देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थम् देवानाम् च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि माम् देवि दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिनी प्राच्याम् रक्षतु मामैन्द्री आग्नेय्यामग्निदेवता दक्षिणेव तु वाराही नैऋत्याम् खड्गधारिणी प्रतीच्याम् वारुणी रक्षेद्वायव्याम् मृगवाहिनी उदीच्याम् पातु कौमारी ऐशान्याम् शूलधारिणी ऊर्ध्वम् ब्रह्माणि मे रक्षेत् अधस्ताद्वैष्णवी तथा एवम् 10 दिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तो दक्षिणे चापराजिता शिखामुद्योदिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्किनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायाम् च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकाम् चित्रघण्टा च महामाया च तालुके बेटा सैंपल चेक કરી લીધું? હા પપ્પા, સેમ્પલ તો ચેક કરી લીધો, પણ તમે બિઝનેસ વધારવા વિશે શું વિચાર્યું છે? બિઝનેસ વધારવો બેટા આ કોઈ બાળકોની રમત નથી. ડેડ, મોદી સરકાર એક સ્કીમ લાવી છે, પ્રધાનમંત્રી વિકસિત ભારત રોજગાર યોજના, જ્યાં સરકાર તમને આવતા 2 વર્ષ સુધી દર મહિને 3000 રૂપિયા સુધીનું ઇન્સેન્ટિવ આપશે, તે પણ દર નવી ભરતી પર. સાચે? ને મેન્યુફેક્ચરિંગમાં તો આ ઇન્સેન્ટિવ 4 વર્ષ સુધી મળશે. શું વાત છે બેટા, તે તો મારી ટેન્શન જ દૂર કરી દીધી. प्रधानमंत्री विकसित भारत रोजगार योजना करीब 3.5 करोड़ नौजवानों को रोजगार के नए अवसर बनाए. યોજનામાં જોડાવા માટે pmvbry.labor.gov.in पर मुलाकात लो. मम्मा ट्राई कर रही है कि बेबी को अच्छी नींद आए, पर ये डायपर चलेगा रात भर बिना लीकेज और रैशेस के? ट्राई न्यू मैमी मोको पैंट्स ऑल नाइट अब्सॉर्ब. इसका वाइडर क्रिस्प स्ट्रॉ सुसु सोखे बार बार बिना हेवीनेस के 12 घंटे तक, और कोकोनट एक्सट्रैक्ट त्वचा रखे कोमल. लीकेज से बचाए, अच्छी नींद आए. मैमी मोको पैंट्स. कामाक्षी चिबुकम् रक्षेद्वाचम् मे सर्वमङ्गला ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकाम् नलकूबरी स्कन्धयोः खड्गिणी रक्षेद्बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यम् गुह्येश्वरी तथा पूतना कामिका मेढ्रम् हृदे महिषवाहिनी कट्याम् भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्पयोर्नारसिंही च पादपृष्ठे तु तैजसी
पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकम् वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वारायी धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकन्न गच्छेत्तु यदीच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सगजाकुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परम् got you dancing. I'll be going back and forth steady with the prancing. Tryna keep up and I'm fast like a cheetah. I could be cold but I'm hot like a Visa. I'll be hitting infinity but the thoughts that it's giving me. I'm about to hit the streets and metal with all the frenemies. The energy coming through my veins as we jump over fences or defense. I'm a pure badass. Bring it back. Badass, let me bring that back. High for the shots and I'm ready
drift and I poof in the thin air. Not bash me. All this is mastery. I struck so casual. Bobby? Yo. Everything's new except the attitude. The all-new Seltos. Badass forever. Kia. Movement that inspires. You work hard for the life you want. It's time to get health insurance that protects it. Let us do the work for you. Schedule an appointment today for free help enrolling in a plan at BeWellNM.com. What's the best that can happen? यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननम् तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते इति देव्याः कवचं सम्पूर्णम्। अथार्गळास्तोत्रम्। ॐ अस्य श्री अर्गळास्तोत्रमन्त्रस्य विष्णुर्षिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जयत्वं देवि चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावि विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके